ಓಂ ಗುರುರ್ಬ್ರಹ್ಮ ಗುರುರ್ವಿಷ್ಣು ಗುರುರ್ದೇವೋ ಮಹೇಶ್ವರಃ ಗುರುಃ ಸಾಕ್ಷಾತ್ ಪರಂ ಬ್ರಹ್ಮ ತಸ್ಮೈ ಶ್ರೀ ಗುರವೇ ನಮಃ. ಓಂ ಸರಸ್ವತ್ಯಂಬ ಸಮೇತ ಸದ್ಯೋಜಾತ ಸೋಮನಾಥ ಶ್ರೀ ಗುರುಪಾದುಕಾಂ ಪೂಜಯಾಮಿ ತರ್ಪಯಾಮಿ ನಮಃ. ಶ್ರೀಬಗಳ ಕವಚಂ ಕೈಲಾಸಾಚಲಮಧ್ಯಗಂ ಪುರವಹಂ ಶಾಂತಂ ತ್ರಿನೇತ್ರಂ ಶಿವಂ ವಾಮಸ್ಥಾ ಕವಚಂ ಪ್ರಣಮ್ಯ ಗಿರಿಜಾ ಭೂತಿಪ್ರದಂ ಪೃಚ್ಛತಿ. ಪಾರ್ವತ್ಯುವಾಚ ದೇವಿ ಶ್ರೀಬಗಳಾಮುಖೀ ರಿಪುಕುಲಾರಣ್ಯಾಗ್ನಿರೂಪಾ ಚ ಯಾ ತಸ್ಯಾಶ್ಚಾಪವಿಮುಕ್ತಮಂತ್ರಸಹಿತಂ ಪ್ರೀತ್ಯಾಧುನಾ ಬ್ರೂಹಿ ಮಾಂ. ಶ್ರೀಶಂಕರ ಉವಾಚ ದೇವಿ ಶ್ರೀಭವವಲ್ಲಭೆ ಶೃಣು ಮಹಾಮಂತ್ರಂ ವಿಭೂತಿಪ್ರದಂ ದೇವ್ಯಾ ವರ್ಮಯುತಂ ಸಮಸ್ತಸುಖದಂ ಸಾಮ್ರಾಜ್ಯದಂ ಮುಕ್ತಿದಂ. ತಾರಂ ರುದ್ರವಧೂಂ ವಿರಿಂಚಿ ಮಹಿಳಾ ವಿಷ್ಣುಪ್ರಿಯಾ ಕಾಮಯುಕ್ ಕಾಂತೆ ಶ್ರೀಬಗಳಾನನೆ ಮಮ ರಿಪುಂ ನಾಶಾಯ ಯುಗ್ಮಂ ತ್ವಿತಿ. ಐಶ್ವರ್ಯಾಣಿ ಪದಂ ಚ ದೇಹಿ ಯುಗಳಂ ಶೀಘ್ರಂ ಮನೋವಾಂಛಿತಂ ಕಾರ್ಯಂ ಸಾಧಯ ಯುಗ್ಮಯುಕ್ಛಿವವಧೂವನ್ಹಿ ಪ್ರಿಯಾಂತೋ ಮನುಃ. ಕಂಸಾರೇ ಸ್ತನಯಂ ಚ ಬೀಜಮಪರಾ ಶಕ್ತಿಶ್ಚ ವಾಣೀ ತಥಾ ಕೀಲಂ ಶ್ರೀಮತಿ ಭೈರವರ್ಷಿ ಸಹಿತಂ ಛಂದೋ ವಿರಾಟ್ ಸಂಯುತಂ. ಸ್ವೇಷ್ಟಾರ್ಥಸ್ಯ ಪರಸ್ಯ ವೇತ್ತಿ ನಿತರಾಂ ಕಾರ್ಯಸ್ಯ ಸಂಪ್ರಾಪ್ತಯೇ ನಾನಾಸಾಧ್ಯ ನಿಯತಂ ನಾಶಾಯ ವೀರ್ಯಾಪ್ತಯೇ. ಧ್ಯಾತ್ವಾ ಶ್ರೀಬಗಳಾನನಾಂ ಮನುವರಂ ಜಪ್ತ್ವಾ ಸಹಸ್ರಾಖ್ಯಕಂ ದೀರ್ಘೈಃ ಷಟ್ಕಯುತೈಶ್ಚ ರುದ್ರಮಹಿಳಾ ಬೀಜೈರ್ನಿವೇಶ್ಯಾಂಗಕೆ. ಧ್ಯಾನಂ ಸೌವರ್ಣಾಸನ ಸಂಸ್ಥಿತಾಂ ತ್ರಿನಯನಾಂ ಪೀತಾಂ ಶುಕೋಲ್ಲಾಸಿನೀಂ ಹೇಮಾಭಾಂಗರುಚಿಂ ಶಶಾಂಕಮುಕುಟಾಂ ಸಚ್ಚಂಪಕಸ್ರಗ್ಯುತಾಂ ಹಸ್ತೈರ್ಮುದ್ಗರಪಾಶವಜ್ರರಶನಾಃ ಸಂಬಿಭ್ರತೀಂ ಭೂಷಣೈಃ ವ್ಯಾಪ್ತಾಂಗೀಂ ಬಗಳಾಮುಖೀಂ ತ್ರಿಜಗತಾಂ ಸಂಸ್ತಂಭಿನೀಂ ಚಿಂತಯೇತ್. ಅಥ ಕವಚಂ ಶಿರೋ ಮೇ ಪಾತು ಓಂ ಹ್ರೀಂ ಐಂ ಶ್ರೀಂ ಕ್ಲೀಂ ಪಾತು ಲಲಾಟಕಂ ಸಂಬೋಧನಪದಂ ಪಾತು ನೇತ್ರೇ ಶ್ರೀಬಗಳಾನನೆ ಶ್ರುತೌ ಮಮ ರಿಪೂನ್ ಪಾತು ನಾಸಿಕಾಂ ನಾಶಯಧ್ವಜಂ ಪಾತು ಗಂಡೌ ಸದಾ ಮಾಮೈಶ್ವರ್ಯಾಣ್ಯನ್ಯಂತು ಮಸ್ತಕಂ ದೇಹಿ ದ್ವಂದ್ವಂ ಸದಾ ಜಿಹ್ವಾಂ ಪಾತು ಶೀಘ್ರಂ ವಚೋ ಮಮ ಕಂಠದೇಶಂ ಸ ನಃ ಪಾತು ವಾಂಛಿತಂ ಬಾಹುಮೂಲಕಂ ಕಾರ್ಯಂ ಸಾಧಯದ್ವಂದ್ವಂತು ಕರೌ ಪಾತು ಸದಾ ಮಮ ಮಾಯಾಯುಕ್ತಾ ತಥಾ ಸ್ವಾಹಾ ಹೃದಯಂ ಪಾತು ಸರ್ವದಾ
अष्टाधिकचत्वारिंशद्दण्डाढ्या बगलामुखी रक्षां करोतु सर्वत्र गृहेरण्ये सदा मम ब्रह्मास्त्राख्यो मनुः पातु सर्वाङ्गे सर्वसन्धिषु मन्त्रराजः सदा रक्षां करोतु मम सर्वदा ॐ ह्रीं पातु नाभिदेशं कटिं मे बगलावतु मुखी वर्णध्वजं पातु लिङ्गं मे मुष्कयुग्मकम् जानुनी सर्वदुष्टानां पातु मे वर्णपञ्चकम् वाचं मुखं तथा पादं षड्वर्णा परमेश्वरी जङ्घायुग्मे सदा पातु बगला रिपुमोहिनी स्तम्भगेति पदं पृष्ठं पातु वर्णत्रयं मम जिह्वां वर्णध्वजं पातु गुल्फौ मे कीलयेति च पादोर्ध्वं सर्वदा पातु बुद्धिं पादतले मम विनाशयपदं पातु पादाङ्गुल्योर्नखानि मे ह्रीं बीजं सर्वदा पातु बुद्धीन्द्रियवचांसि मे सर्वाङ्गं प्रणवः पातु स्वाहा रोमाणि मे वतु ब्राह्मी पूर्वदले पातु चाग्नेय्यां विष्णुवल्लभा माहेशी दक्षिणे पातु चामुण्डा राक्षसेवतु कौमारी पश्चिमे पातु वायव्ये चापराजिता वाराही चोत्तरे पातु नारसिंही शिवेवतु ऊर्ध्वं पातु महालक्ष्मीः पाताले शारदावतु इत्यष्टौ शक्तयः पान्तु सायुधाश्च सवाहनाः राजद्वारे महादुर्गे पातु मां गणनायकः श्मशाने जलमध्ये च भैरवाश्च सदावतु द्विभुजा रक्तवसनाः सर्वाभरणभूषिताः योगिन्यः सर्वदा पान्तु महारण्ये सदा मम इति ते कथितं देवि कवचं परमाद्भुतम् श्रीविश्वविजयं नाम कीर्तिश्रीविजयप्रदम् अपुत्रो लभते पुत्रं धीरं शूरं शतायुषं निर्धनो धनमाप्नोति कवचस्यास्य पाठतः जपित्वा मन्त्रराजन्तु ध्यात्वा श्रीबगलामुखीम् पठेदिदं हि कवचं निशायां नियमात्तु यः यद्यत्कामयते कामं साध्यासाध्ये महीतले तत्तत्काममवाप्नोति सप्तरात्रेण शङ्करी गुरुं ध्यात्वा सुरां पीत्वा रात्रौ शक्तिसमन्वितः कवचं यः पठेद्देवि तस्यासाध्यं न किञ्चन यं ध्यात्वा प्रजपेन्मन्त्रं सहस्रं कवचं पठेत् त्रिरात्रेण वशं याति मृत्युं तं नात्र संशयः लिखित्वा प्रतिमां शत्रोः सतालेन हरिद्रजा लिखित्वा हृदि तन्नाम तं ध्यात्वा प्रजपेन्मनुम् एकविंशद्दिनं यावत् प्रत्यहं च सहस्रकम् जप्त्वा पठेत्तु कवचं चतुर्विंशतिवारकम् संस्तम्भो जायते शत्रोः नात्र कार्या विचारणा विवादे विजयस्तस्य सङ्ग्रामे जयमाप्नुयात् श्मशाने च भयं नास्ति कवचस्य प्रभावतः नवनीतं चाभिमन्त्र्य स्त्रीणां दद्यान्महेश्वरी वन्ध्यायां जायते पुत्रो विद्याबलसमन्वितः श्मशानाङ्गारमादाय भौमे रात्रौ शनावथ पादोदकेन स्पृष्ट्वा च लिखेल्लौहशलाकया भूमौ शत्रोः स्वरूपं च हृदि नाम समालिखेत् हस्तं तद्धृदये दत्त्वा कवचं तिथिवारकम्
ध्यात्वा जपेन्मन्त्रराजं नवरात्रं प्रयत्नतः म्रियते ज्वरदाहेन दशमेन्हि न संशयः भूर्जपत्रेष्विदं स्तोत्रम् अष्टगन्धेन संलिखेत् धारयेद्दक्षिणे बाहौ नारी वामभुजे तथा सङ्ग्रामे जयमाप्नोति नारी पुत्रवती भवेत् ब्रह्मास्त्रादीनि शस्त्राणि नैव कृन्तन्ति तञ्जनम् सम्पूज्य कवचं नित्यं पूजायाः फलमालभेत् बृहस्पतिसमो वापि विभवे धनदोपमः कामतुल्यश्च नारीणां शत्रूणां च यमोपमः कवितालहरी तस्य भवेद्गङ्गाप्रवाहवत् गद्यपद्यमयी वाणी भवेद्देवी प्रसादतः एकादशशतं यावत् पुरश्चरणमुच्यते पुरश्चर्याविहीनं तु न चेदं फलदायकम् न देयं परशिष्येभ्यो दुष्टेभ्यश्च विशेषतः देयं शिष्याय भक्ताय पञ्चत्वं चान्यथाप्नुयात् इदं कवचमज्ञात्वा भजेद्यो बगलामुखीं शतकोटिजपित्वापि तस्य सिद्धिर्न जायते दाराढ्यो मनुजोऽस्य लक्षजपतः प्राप्नोति सिद्धिं परां विद्यां श्रीविजयं तथा सुनियतं धीरं च वीरं वरम् ब्रह्मास्त्राख्यमनुं विलिख्य नितरां भूर्जेष्टगन्धेन वै धृत्वा राजपुरं व्रजन्ति खलु ये दासोऽस्ति तेषां नृपः सौवर्णासनसंस्थितां त्रिनयनां पीतां शुकोल्लासिनीं हेमाभाङ्गरुचिं शशाङ्कमुकुटां सच्चम्पकस्रग्युतां हस्तैर्मुद्गरपाशवज्ररशनाः संबिभ्रतीं भूषणैः व्याप्ताङ्गीं बगलामुखीं त्रिजगतां संस्तम्भिनीं चिन्तयेत् ॐ बगलार्पणमस्तु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।